स्वागतम्। स्नातककक्षायां भवतां समेषां हार्दम् अभिनन्दनम्। अस्यां कक्षायां ऋग्वेदप्रातिशाख्यविषये भवन्तः सर्वे ज्ञानं लप्स्यन्ति। वेदस्य अध्ययनम् उत ज्ञानं सर्वेभ्यः संस्कृतछात्रेभ्यः परमावश्यकम् अस्ति। यतोहि समेषां ज्ञानपरम्पराणाम् आधारभूतः अयं वेदः एव। भवन्तः सर्वे जानन्ति वेदाः चत्वारः सन्ति, ऋग्यजुस्साम अथर्व इति। एतेषु वेदेषु मन्त्राः वर्तन्ते। तेषां मन्त्राणाम् उच्चारणं कथं स्यात्? मन्त्रे ये वर्णाः यानि अक्षराणि तेषाम् उच्चारणकाले कुत्र विरामः, कुत्र च सन्धिः, किञ्च तदतिरिच्य तेषां मन्त्राणां सम्यक्तया ज्ञानं तु तदा एव जातु सम्भावि यदा छात्रः वैदिकव्याकरणविषये सम्यक्तया ज्ञानं लभ्येत। अतः अस्मिन् अध्ययनक्रमे सम्प्रति प्रथमे पाठे भवन्तः वेदप्रातिशाख्यविषये तत्रापि शौनकीय ऋग्वेदप्रातिशाख्यविषये ज्ञानं प्राप्स्यन्ति। तर्हि पाठं पठामः। अयि भो अध्येता, इतः प्राक् मया प्रातिशाख्य इति शब्दः उच्चारितः खलु? तर्हि अत्र सर्वप्रथमम् इदं जिज्ञासा समुत्पद्येत यत् किं नाम प्रातिशाख्यम्? अत्र उत्तरं तु तावत् शब्दे एव वर्तते। यतोहि शाखा शाखा प्रतिशाखा इति उच्यते। तत्र प्रतिशाखासम्बद्धं ज्ञानं प्रातिशाख्यम् इति। भवन्तः जानीयुः यत् वेदानां बहवः शाखाः सन्ति। ताः शाखाः वस्तुतः उच्चारणभेदौ जनिताः उत्पन्नाः इति एवं वक्तुं शक्यते। तर्हि प्रतिशाखम् उच्चारणस्य कश्चन विधिर्वर्तते। तस्य विधेः सम्यक्तया ज्ञानं तत्तद्वेदसम्मतप्रातिशाख्यग्रन्थेषु स्यात्। यथा ऋग्वेदप्रातिशाख्यम्। अस्य प्रातिशाख्यस्य रचनाकारः वर्तते शौनकः। शौनकनामकः ऋषिः। ऋग्वेदे शाखाविशेषे मन्त्राणाम् उच्चारणं कथं स्यात् इति तदर्थं ये नियमाः तेषां नियमानां सम्यक्तया प्रतिपादनं तेन शौनकऋषिणा प्रत्यपादि। अस्तु, तर्हि शौनकीयं ऋग्वेदप्रातिशाख्यविषये ज्ञानम् अर्जयामः। तत्र इदमपि अस्माभिः ध्येयं यत् कस्यचिदपि शास्त्रस्य अनुबन्धचतुष्टयं भवति। तर्हि नूनमेव अस्य प्रातिशाख्यस्यापि अनुबन्धः स्यात्। तम् अनुबन्धं विष्णुमित्र एवं प्रस्तौति। सः किं वक्ति? शास्त्रावतारं सम्बन्धं विषयञ्च प्रयोजनं ज्ञात्वा ग्राह्यं भवेच्छास्त्रम् इति शिष्टानुशासनम् इति। अत्र शास्त्रावतारं स एवं वक्ति। शौनको गृहपतिर्वै नैमिषीयस्तु दीक्षितैः दीक्षासु चोदितः प्राह सत्रे तु द्वादशाहिके। अत्र शास्त्रावतारम् अर्थात् शास्त्रस्य अवतरणं। कः शास्त्रस्य प्रणेता? कुत्र अस्य शास्त्रस्य प्रणयनम् अभवत्? कदा अभवत् इति एतत् सम्बन्धं यत्किमपि ज्ञानं भवति तदेव शास्त्रावतारमिति। तदनन्तरं भवति सम्बन्धः, ततः परं विषयः, ततः प्रयोजनम् इति एते चत्वारः अनुबन्धाः भवन्ति। तर्हि शास्त्रावतारं विषये किमपि ज्ञानं कुर्मः। अत्र शास्त्रावतारविषये वदति शौनको गृहपतिर्वै नैमिषीयस्तु दीक्षितैः दीक्षासु चोदितः प्राह सत्रे तु द्वादशाहिके। श्लोकेन स्पष्टमस्ति यत् शिष्यैः प्रेरितः यदा शिष्याः पप्रच्छुः, हे आचार्य, प्रातिशाख्यविषये अस्माकं ज्ञानं यथा स्यात् तथा वदन्तु भवन्तः इति यदा शिष्यैः प्रेरिताः आसन् आचार्याः शौनकाः, तस्मिन् समये पुरा
ऋक् प्रातिशाख्यम् इति अस्य ग्रन्थस्य प्रातिशाख्यग्रन्थस्य अथवा प्रातिशाख्यशास्त्रस्य इति वक्तुं शक्यते 12शाहिकाभिधाने सत्रे अर्थात् 12 दिनेषु 12 दिनात्मकं यत् सत्रम् आसीत् अध्ययनाध्यापनस्य तस्मिन् 12 दिनात्मके सत्रे अस्य ऋक् प्रातिशाख्यस्य प्रणयनं व्यधायि शौनकेन। न केवलम् इदं प्रातिशाख्यं रचयामास आचार्यः शौनकः, किञ्च तस्य अध्ययनमपि तेन अकारि। तथा हि शौनकः शास्त्रस्य प्रथमः वक्ता इति एवं वक्तुं शक्यते। अस्तु, तर्हि सम्प्रति विषये ज्ञानं कुर्मः। नाम यः द्वितीयः अनुबन्धः अस्ति अस्य ऋक् प्रातिशाख्यस्य, तर्हि ऋक् प्रातिशाख्यग्रन्थस्य विषयः कः? अस्य विषयः अस्ति ऋचां लक्षणकथनं। ऋचाम् अर्थात् मन्त्राणां लक्षणं किं? कथं वक्तुं शक्यते यत् अयं मन्त्रः प्रत्येकस्य मन्त्रस्य अथवा प्रत्येकस्य वस्तुनः किमपि लक्षणं भवति, तेन लक्षणेन लक्षितं तद्वस्तु भवति। तथैव मन्त्राणामपि लक्षणं भवति। तेषां लक्षणं कथं भवति इति अस्य ज्ञानम् अस्मिन् प्रातिशाख्यग्रन्थे क्रियते। अतः अयमेव लक्षणकथनं मन्त्राणाम् अस्य प्रातिशाख्यग्रन्थस्य विषयः भविष्यति। अस्तु, तर्हि तृतीयः यः अनुबन्धः वर्तते सः अस्ति सम्बन्धः। सम्बन्धः कः? तर्हि प्रतिपाद्यप्रतिपादकभावः। कश्चन प्रतिपाद्यः भवति, कश्चन प्रतिपादकः भवति। तर्हि तयोः यः सम्बन्धः, तयोः यः भावः, सः एव सम्बन्धः। तर्हि चतुर्थः अनुबन्धः भवति प्रयोजनम्। उच्यते एव अस्माभिः कि प्रयोजनमनुद्दिश्य मन्दोऽपि न प्रवर्तते। अतः अस्य ऋक् प्रातिशाख्यग्रन्थस्यापि अथवा ऋक् प्रातिशाख्यस्य अथवा ऋक् प्रातिशाख्यशास्त्रस्य अपि किमपि प्रयोजनं स्यात्। तर्हि प्रयोजनमुच्यते पुरुषार्थचतुष्टयसिद्धिः। कथं पुरुषार्थचतुष्टयसिद्धिः इति चेत् उच्यते वेदाभ्यासः सकलपुरुषार्थसिद्धेः कारणम् इति वैदिकसिद्धान्तः। यदि वेदस्य अभ्यासः क्रियते तर्हि तेन स्वतः एव समेषां पुरुषार्थानां सिद्धिः भवत्येव। के च ते पुरुषार्थाः? उच्यते धर्मार्थकाममोक्षाः इति। तर्हि यथाविधि वेदाभ्यासेन तेषां सिद्धिर्भवति तादृशः प्रयासः अस्माभिः विधेयः, तेनैव पुरुषार्थचतुष्टयसिद्धिः भवति। किमर्थम् उच्यते? हेतुः उच्यते सर्वविद्यास्थानत्वात् वेदस्य। स च वेदाभ्यासः पञ्चधा क्रियते इति दक्षः प्रतिपादयति। तद्यथा वेदस्वीकरणं पूर्वं विचारोऽभ्यसनं जपः तद्दानं चैव शिष्येभ्यो वेदाभ्यासो हि पञ्चधा। वेदस्य अभ्यासः पञ्चप्रकारेण क्रियते उच्यते। सर्वप्रथमं तु भवति अध्ययनम्। अध्ययने किम् अपेक्षते? एकः अध्येता स्यात्, एकः अध्यापकः। यः अध्येता स एव श्रोता। तर्हि यः श्रोता भवति सः आचार्यस्य दक्षिणतः उपविश्य यथा श्रुतम् उच्चरेत् तदेव अध्ययनं। ततः परम् अभ्यसनं। वेदाभ्यासस्य अयं द्वितीयः प्रकारः अभ्यसनं। तत्र उच्यते श्रुतं मन्त्रं द्रुतगत्या तावदुच्चरेत् यावद्धारणं न स्यात्। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा इति द्रुतगत्या तस्य उच्चारणं कुर्यात्। तदनन्तरं तृतीयः भवति जपः। मन्त्रप्रयोगकाले मध्यमगत्या स्वरेण च उच्चरेत्। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा इति एवं रूपेण जपं कुर्यात्। ततः अध्यापनं। सुयोग्यब्रह्मचारिणे सविधिवेदप्रदानम् अध्यापनं। प्रत्येकं शास्त्रस्य कश्चन अधिकारी भवति। तर्हि अस्य वेदस्यापि कश्चन अधिकारी स्यात्। कः अधिकारी अस्ति? तर्हि उच्यते सुयोग्यः ब्रह्मचारी। स एव अस्य वेदाभ्यासस्य अधिकारी। अतः तस्मै सुयोग्यब्रह्मचारिणे सविधिवेदप्रदानम् एव अध्यापनम् इति। पुनश्च अन्तिमः भवति क्रमः विचारः।
सति सामर्थ्ये पूर्वोक्त संपूर्ण फलेच्छया वेदानुसंधानं विचारः। पूर्वोक्त संपूर्ण फलेच्छया अर्थात पुरुषार्थ चतुष्टय सिद्धि यथा स्यात् तथा सम्यक्तया यदा वेदानुसंधानं क्रियते तदा इदमेव अनुसंधानं विचारः इति उच्यते। इति एवं रीत्या पञ्चधा वेदाभ्यासः क्रियते। यः अस्माभिः अन्तिमः क्रमः उक्तः सः आसीत् विचारः। योऽयं विचारः सोऽपि द्विविधः भवति, अर्थतः लक्षणतश्च इति। वेदम् अर्थतः अवश्यं जानीयात्। यत्किमपि अस्माभिः पठ्यते यदुच्चार्यते योऽयं यः कश्चन अपि मन्त्रः तस्य सम्यक्तया अर्थावबोधः यः उच्चारणं करोति सः तस्मै स्यात्। यः उच्चारणं करोति तस्मै अर्थावबोधः अपि भवेत्। सः सम्यक्तया तस्य मन्त्रस्य अर्थं जानीयात् इति भावः। किमर्थम् उच्यते स्थाणुरयं भागहारः किलाभूत् अधीत्य वेदं न विजानाति योऽर्थं योऽर्थज्ञ इत् सकलं भद्रमश्नुते नाकमेति ज्ञानविधूतपाप्मा। अर्थात यः अर्थं न जानाति सः स्थाणुवत् भवति। स्थाणुवत् सः भारहारः इति उच्यते। अतः तस्य कीदृशी गतिः भवति उच्यते कि वेदम् अधीत्य अपि सः अर्थं न जानाति। वेदः तु अधीतः परन्तु तस्य मन्त्रस्य कः अर्थः इति सः न जानाति। अत एव तस्मै उक्तं कि सः स्थाणुवत्। ततः यः अर्थज्ञः यः अर्थं जानीयात् तदर्थं किमुच्यते? सः कथं भवेत्? उच्यते यः अर्थज्ञः भवति, यः अर्थं जानीयात्, अर्थवेत्ता भवति, सः सकलं भद्रम् अश्नुते, सकलं शुभं प्राप्नोति, विन्दति। किञ्च यच्चरमसुखं यत्परमसुखं नाकप्राप्तिः, स्थानविशेषप्राप्तिः, स्वर्गविशेषप्राप्तिः अपि तस्य भवति। किञ्च ज्ञानविधूतपाप्मा, तस्य सकलमपि पापं क्षीणं गच्छति। ततः सः ज्ञानरूपी अग्निना प्रज्वालितः सः नाकं प्राप्नोति, स्थानविशेषं प्राप्नोति इति भावः। सम्प्रति मन्त्राणां लक्षणविषये ज्ञानं कुर्मः। किं नाम लक्षणं? वस्तुतः लक्षणं च मन्त्राणां स्वरवर्णाक्षरमात्रादिलक्षितं। तथा च लक्षणतः जानीयात् यं विना वेदप्रयोगकर्मणः फलमेव न लभ्यते। यदि लक्षणं न जानाति तर्हि वेदप्रयोगकर्मणः तस्य फलं सः न विन्दति। उक्तं हि लक्षणं यो न वेत्त्रिक्षु न कर्मफलभाग् भवेत्, लक्षणज्ञो हि मन्त्राणां सकलं भद्रमश्नुते। अतः सः न केवलं मन्त्राणाम् अर्थं जानीयात् अपितु तदतिरिच्य तत् लक्षणमपि सः जानीयात्। तेन सः यत्कर्म करोति तस्य मन्त्रस्य उच्चारणात् तस्य कर्मणः सिद्धिरपि सः अर्जयति इति भावः। तस्मात् पूर्वं लक्षणम् उक्तं शास्त्रे, यतः लक्षणपूर्वकं हि अर्थपरिज्ञानं भवति। यदि लक्षणस्य ज्ञानं न भवति चेत् तस्य अर्थस्य ज्ञानमपि न भविष्यति, सम्यक्तया अर्थावबोधः न भवति इति भावः। उच्यते स्वरो वर्णोक्षरं मात्रा दैवं योगार्षमेव च मन्त्रं जिज्ञासमानेन वेदितव्यं पदे पदे। किं किं कः स्वरः अस्ति, के च वर्णाः, किम् अक्षरं, काः मात्राः, किं तस्य प्रयोजनं, किञ्च तन्मन्त्रं दैवं वर्तते, आर्षं वर्तते इति एतत् सर्वं मन्त्रं जिज्ञासमानेन। मन्त्रविषये एते सर्वेपि विषयाः तेन मान्त्रिकेण अथवा यः उच्चारणं करोति तेन अध्येत्रा तस्य ज्ञानं करणीयं। तस्य पदे पदे ज्ञानं कृत्वैव सः अर्थस्य परिज्ञानं कर्तुं पारयेत्। अतः परं वेदस्य पाठप्रकारविषये ज्ञानं कुर्मः। वेदस्य पाठः यः भवति स तु त्रिविधः भवति, त्रैविधिकः पाठः। आदौ संहितापाठः यः निर्भुजपाठः इत्यपि उच्यते। वस्तुतः संहितायाः अध्ययनं निर्भुज इति नाम्ना प्रसिद्धः आचार्येषु। तत्र द्वयोः पदयोः अक्षरयोर्वा मध्ये अवकाशं विना यः पाठः भवति तादृशः पाठः निर्भुज इति कथ्यते। यदा अवकाशः न दीयते, साक्षात् अवकाशं विनैव तस्य पाठः क्रियते। प्रतृण्णपाठः पदपाठः वा, अयं द्वितीयः प्रकारः पदपाठः।
तत्र सन्धि इत्यादिकम् इति एतेषां समेषां ज्ञानं करणीयं भवति। तर्हि किञ्च सन्धिविच्छेदं कृत्वा तस्य पाठः करणीयः भवति। अतः एव उच्यते शुद्धे द्वे पदे अक्षरे वा सन्धिम् अकुर्वन् कश्चित् उच्चारयति तदा प्रतृण्ण इति पाठप्रकारकः भवति। उभयव्याप्तपाठः क्रमपाठः वा अयं तृतीयः प्रकारः वर्तते पाठस्य। अत्र पूर्वोक्तद्वयोः पाठयोः पद्धतिः आश्रियेते। संहितां पदम् इति उभयं यदा पठ्यते तदा उभयव्याप्तपाठः भवति। अमुमेव क्रम इत्यपि वदन्ति। अस्यैव अपरसंज्ञा क्रम इति। अस्य पाठप्रकारस्य प्रमाणं स्वयं भगवती श्रुतिरेव अस्ति। यथा ऐतरेय आरण्यके यद्धि सन्धिं विवर्तयति तन्निर्भुजस्य रूपम्, अथ यच्छुद्धे अक्षरे अभिव्याहरति तत् प्रतिणास्य अग्र उ एवोभयम् अन्तरेण उभयं व्याप्तं भवति। ऐतिरेय प्रमाणानुगुणमेव वेदपाठप्रकारस्य प्रयोजनम् उच्यते। अस्य वेदपाठप्रकारस्य किं प्रयोजनम्? अस्यापि प्रयोजनं किमपि भवेत्। तर्हि उच्यते प्रतिपाठस्य प्रयोजनविशिष्टम् अन्यादकामो निर्भुजं ब्रूयात्। यदि कोऽपि अन्नं प्राप्तुम् इच्छति, अन्नं वाञ्छति, तर्हि तु सः निर्भुजपाठं कुर्यात्। यदि स्वर्गं वाञ्छति कि स्वर्गावाप्तिः स्यात् तर्हि तु प्रतृण्णपाठः तदर्थम् अपेक्षितः, अतः सः प्रतृण्णपाठं कुर्यात्। यदि ऐहिकं पारलौकिकम् उभयमपि फलं वाञ्छति तर्हि उभयपाठं सः कुर्यात्। अतः एव उच्यते निर्भुज अर्थात् संहितापाठम् अन्नकामनया ऐहिकसुखप्रदं निर्भुजम् इति। अप्रतृण्णपद्धतया स्वर्गकामनया उच्चरेत्, स्वर्गप्रदं प्रतृण्णम् इति उच्यते। अथ च अन्नस्वर्गोभयकामः उभयव्याप्तक्रमपाठम् अभ्यसेत्, उभयप्रदम् उभयव्याप्तम् इति भावः। तर्हि वेदपाठस्य सम्यक् ज्ञानं कथं स्यात्? कथं कोऽपि वेदोक्तमन्त्राणां सम्यक्तया पाठं कर्तुं पारयेत् इत्येतदर्थं तु शास्त्रमेव शरणम्। इत्थं हि स्वलाभार्थं वेदं यथारूपम् अभ्यसेत्। तस्माच्च वेदाक्षराणां गुरुत्वं लघुतासाम्यं ह्रस्वदीर्घप्लुतानि च लोपागमविकाराश्च प्रकृतिर्विक्रमः क्रमः स्वरितोदात्तनी च त्वं श्वासो नादस्तथोभयम्। अक्षरेषु गुरुत्वमपि भवति, लघुतापि भवति, साम्यमपि भवति। कानिचन ह्रस्व अक्षराणि भवन्ति, कानिचन च दीर्घाक्षराणि भवन्ति, कानिचन प्लुतानि भवन्ति। तत्र अक्षरेषु लोपः अपि भवति, केषाञ्चन कस्यचित् अक्षरस्य आगमः भवति, कस्यचित् विकारः भवति, तस्य उच्चारणस्वरूपं परिवर्त्यते। प्रकृतिः अपि भवति, विक्रमः, क्रमः। एतदतिरिच्य उच्चारणकाले स्वरित, उदात्त, नीच इति एतत् सर्वम् उच्चारण ये भेदाः सन्ति तत्सर्वं ज्ञानम् अस्माभिः कर्तव्यं। तज्ज्ञानाय शास्त्रमेव शरणम्। तदेव यद् पूर्वमुक्तं गुरूणि अर्थात् दीर्घाणि, साम्यम् अर्थात् समत्वम्, अथ च ह्रस्वत्वं लघु, एवं च प्लुतत्वम्। एतदतिरिच्य लोपः, कुत्र लोपः भवति अक्षरेषु, कुत्र च आगमः भवति, कुत्र तस्मिन् अक्षरविशेषे विकारः भवति। प्रकृतिः अर्थात् प्रगृह्यः, विक्रमः अर्थात् विक्रान्तः, प्रकृतोपधा, क्रमश्च यथा यत्र वर्णः स्वरानुसारोपहितः तत्र द्वित्वं भवति। यदि स्वरेण युक्तः यदि वर्णः भवति चेत् तत्र द्वित्वं भवति। स्वरितत्वम्, उदात्तत्वम्, अनुदात्तत्वं, श्वासत्वं, नादत्वम्, उभयम् अर्थात् श्वासनादत्वं च एतत् सर्वमपि ज्ञातव्यम्। एतत् सर्वम् अक्षरोच्चारणप्रकाराः, अतः एतत् सर्वमपि अस्माभिः ज्ञातव्यं। तदर्थं च प्रातिशाख्यस्य अध्ययनम् अनिवार्यम्। पुनश्च अस्य अध्ययनं छात्रः अथवा यः इच्छुकः, यः ब्रह्मचारी सः कुत्र कुर्यात्? तर्हि स्वयमेव तस्य अध्ययनेन न सयुज्यति। तत्र तु आचार्यः अपेक्षितः। अतः तत्रापि उच्यते वेदाभ्यासरतः वटुः शास्त्रान्तराभिज्ञः पण्डितः
अज्ञः जडः परस्पराध्यापकः योऽस्ति तस्मात् वेदं न स्वीकुर्यात्। कुत्र कुत्र गत्वा वेदाध्ययनं न करणीयम् इति उच्यते। कुत्र कुत्र गत्वा न कुर्यात्? शास्त्रान्तराभिज्ञः यः केवलम् एकमेव शास्त्रं जानीयात् तादृशः यः पण्डितः तेन वेदाध्ययनं न करणीयं। तदतिरिच्य यः अज्ञः यः न जानाति, जडः यः मूर्खः अस्ति, परस्पराध्यापकः यः अस्ति, नाम अहं भवन्तम् एतत् शास्त्रं पाठयामि, भवान् माम् एतत् शास्त्रं पाठयतु इति एवं परस्पराध्यापनं न भवेत्। तादृशी यदि स्थितिः अस्ति चेत् तेन वेदस्य अध्ययनं न करणीयम्। अपि तु अधीतप्रातिशाख्यादेव पठेत्। अर्थात् यः पूर्वमेव प्रातिशाख्यस्य ज्ञानं कृतवान् तादृशः यः विद्वान् वर्तते तस्य समीपे गत्वा वेदाध्ययनं करणीयम्। उक्तं हि विष्णुमित्रेण वटवः पण्डिताः मूर्खाः अन्योन्याध्यापकाश्च ये दोषं कुर्वन्ति ते गूढास्तस्मात् वृद्धं तु सेवयेत्। एते सर्वे ये पूर्वोक्ताः ते दोषम् आचरन्ति, यत्किमपि दोषं तु ते आचरन्ति एव। अतः केवलं यः ज्ञानवृद्धः अस्ति, वयोवृद्धः अस्ति, तस्य समीपे गत्वैव वेदाध्ययनं करणीयं, प्रातिशाख्याध्ययनं वा करणीयम् इति भावः। तत्र पूर्वस्मिन् श्लोके वृद्धमिति उक्तं। तर्हि वृद्धस्य लक्षणम् उच्यते यः साधुतया लक्षणं जानाति तादृशः विद्यावृद्धः इति भावः। स एव आचार्यत्वेन गृह्णीयात्। यथोक्तं पदक्रमविभागज्ञो वर्णक्रमविचक्षणः स्वरमात्राविशेषज्ञो गच्छेद् आचार्यसम्पदम्। कः अस्ति आचार्यः? उच्यते यः पदक्रमविभागज्ञः, यः पदक्रमविषये जानीयात्। न केवलं पदक्रमविषये अपि तु वर्णक्रमविषयेपि सः पण्डितः भवेत्। तदतिरिच्य यः स्वरमात्राविशेषज्ञो भवेत्, कुत्र उदात्तः, कुत्र अनुदात्तः, कुत्र स्वरितः, कुत्र दीर्घः स्वरः, कुत्र प्लुतः स्वरः स्यात्, कुत्र स्वरस्य विकारः अस्ति इति एतत् सर्वं यः सम्यक्तया जानीयात् स एव वृद्धः, ज्ञानवृद्धः, विद्यावृद्धः। तं पुरतः एव गत्वा वेदाध्ययनं करणीयम् इति भावः। अक्षराणां विषये इतः प्राक् अस्माभिः उक्तं, तद्विषये उच्यते पुनः अष्टौ समानाक्षराणि आदितः भवन्ति इति। समानाक्षरसंज्ञा अष्टौ अक्षराणां कानि तानि? तर्हि आदितः अ इति आरभ्य अ, आ, रि, रि, इ, उ, उ इति। एतेषां क्रमः तु लोकवदेव, नाम यथा लौकिकसंस्कृते भवति तथैव। किञ्च तत्र लोके अयं वर्णक्रमः, एतेषां वर्णानां क्रमः द्वेधा प्रचलितो भवति। तत्र प्रथमः क्रमः भवति अ, आ, रि, रि, इ, उ, उ, ए, ओ, ऐ, औ इति। अथ च यः द्वितीयः वर्णक्रमः भवति सः तु वर्तते अ, आ, तदनन्तरं इ, उ, उ, रि, री, ए, ऐ, ओ, औ इति। यः कोऽपि क्रमः आश्रयणीयः उच्चारणकर्ता केनापि क्रमेण सः उच्चारणं कर्तुं पारयति। अत्र ऋग्वेदप्रातिशाख्ये आचार्यस्य प्रयोगात् प्रथमः एव क्रमः स्वीकृतः इति अनुमीयते। तत्र प्रातिशाख्यविषये, ऋक्प्रातिशाख्यविषये विशेषतया उच्यते यत् तत्र यः प्रथमः क्रमः नाम अ, आ, रि, इ, उ, उ, ए, ओ, ऐ, औ यः प्रथमः क्रमः वर्तते स एव तत्र आश्रियते प्रातिशाख्ये इति प्रायः दृश्यते। यथा क्रमं समानाक्षरेभ्यः पराणि 4 सन्ध्यक्षरसंज्ञकानि भवन्ति, यतः तानि अकार इकारयोः संयोगेन उत्पद्यन्ते। अकारस्य इकारेण, उकारेण, एकारेण, ओकारेण च सन्धौ निष्पद्यन्ते तानि, तस्मात् तानि सन्ध्यक्षराणि इति उच्यन्ते। यथा अकार इकारयोः सन्धौ एकारः, ए इति अक्षरम्। अकार उकारयोः सन्धौ ओ, अकार एकारयोः सन्धौ ऐ, एवं अकार ओकारयोः सन्धौ औ। तर्हि एतानि 4 सन्ध्यक्षराणि सन्ति। एते स्वराः। समानाक्षरसन्ध्यक्षरसंज्ञयोः ये वर्णाः परिगृहीताः ते सर्वे 12 वर्णाः स्वरसंज्ञाः भवन्ति।
अष्टौ समानाक्षराणि अथ च 4 सन्ध्यक्षराणि आहत्य 12 भवन्ति। एते स्वरसंज्ञाः, एतेषां स्वरसंज्ञा, एतेषां वर्णानां स्वरसंज्ञा भवति। एतेष्वेव उदात्त अनुदात्त स्वरित प्रचया स्थिताः मन्तव्याः। वस्तुतः ध्वननमेव शब्दनम्। एतेषाम् अक्षराणां यत् ध्वननं शब्दनं तदेव तेषाम् अक्षराणां गुणः। स्वर इति शब्दस्य, स्वर इति पदस्य अथवा स्वर इति शब्दस्य उत्पत्तिः यदि व्युत्पत्तिः यदि उच्यते चेत् स्वर्यन्ते शब्द्यन्ते इति स्वराः। येषाम् उच्चारणात् को अपि ध्वनिः भवति, को अपि ध्वनिः स्यात्, त एव स्वराः। स्वराणां क्रमे यथा अ, आ, रि, रि, इ, ई, उ, ऊ, ए, ओ, ऐ, औ इति अयं क्रमः। अत्र लृकारस्य स्वरसंज्ञा न कृता, तस्य स्वरत्वं पृथक् सूत्रितम्। एवमेव अनुस्वार विसर्गयोः अपि पृथक्तया वर्णत्वेन गणना कृता वर्तते, स्वरत्वेन गणना कृता वर्तते। अत्र अस्मिन् क्रमे न कृता। प्लुतानुस्वारयोः वैशिष्ट्यम्। इपरो दीर्घवत् प्लुतः, ईकारपरः प्लुतो दीर्घवत् प्रत्येतव्यः इति भाष्यम्। ऋग्वेदक्रमपाठे सानुनासिक इकारस्य इति न सह सन्धौ एकः ईकारः निरनुनासिकः आपद्यते, तथा एव प्लुत ईकारः निरनुनासिकश्च आपद्यते। क्रमसंहितायां पूर्ववचने इत्वं निरनुनासिकं भवति, द्वितीये वचने अननुनासिकस्त्रिमात्रस्तु भवति। यथा विन्दति इति, विन्दति ऋक्क्रम 10:1:40 अपरं सूत्रं वर्तते अनुस्वारो व्यञ्जनं वा स्वरो वा। वर्णसमाम्नाये अम् इति अनुस्वारः पठ्यते। अम् इत्यस्य अनुस्वार इति संज्ञा। सः कांश्चित् स्वरधर्मान् गृह्णाति, कांश्चित् व्यञ्जनधर्मान् गृह्णाति। अयोऽयम् अनुस्वारः सः। यथा ह्रस्वत्वं, दीर्घत्वं, प्लुतत्वम्, उदात्तत्वम्, अनुदात्तत्वं, सरितत्वम् इति स्वरधर्माः, एते स्वरधर्माः अनुस्वारेण गृह्यन्ते। तथैव अर्धमात्रकालता स्वरवशेन उदात्तानुदात्तस्वरितत्वं संयोगश्चेति व्यञ्जनधर्माः अपि अनेन अनुस्वारेण गृह्यन्ते। तथा उभयधर्मयोगाद् उभयस्वभावः स्वरवञ्जनयोः अन्यद्वर्णान्तर इति अयम् अनुस्वारः स्वीक्रियते। तर्हि एतावता अस्मिन् पाठे अस्माभिः सर्वप्रथमं तु ऋक्प्रातिशाख्यस्य अनुबन्धविषयज्ञानं लब्धं। यत् तत्र अनुबन्धचतुष्टयं यथा अन्येषां शास्त्राणां भवति तथैव अत्रापि ऋक्प्रातिशाख्येपि अनुबन्धचतुष्टयं भवति। तत्र अधिकारिलक्षणमपि उक्तं। किञ्च शास्त्रावतारम् अर्थात् अस्य शास्त्रस्य अवतरणं केन कृतं, शौनकेन कृतं, द्वादशाहिके सत्रे कृतम् इत्यपि भवता ज्ञानं लब्धं। तदनन्तरम् अस्मिन् प्रातिशाख्ये उच्चारणस्य प्रक्रिया कथं भवति, मन्त्राणाम् उच्चारणप्रक्रिया, किञ्च मन्त्राणां किं लक्षणम् इति अस्मिन् विषये अस्माभिः ज्ञातं लब्धं। तत्र आदौ स्वरविषये ज्ञानम् अस्माभिः अर्जितं। यत् 8 स्वराः भवन्ति समानाक्षराः, किञ्च 4 सन्ध्यक्षराः भवन्ति इति आहत्य 12 स्वराः भवन्ति। तदतिरिच्य अम् इति यः अनुस्वारः सः प्लुतत्वेन गृह्यते। एतदतिरिच्य यः ऋकारः तस्य अत्र एतेषु 12 वर्णेषु गणना नास्ति। एतौ ये 8 स्वराः सन्ति तेषामपि क्रमद्वयं वर्तते। अथ च योऽयं क्रमः सः लौकिक शास्त्रवत् लौकिकव्याकरणवत् एव अत्रापि भवति इति इत्थम् अस्मिन् पाठे अस्माभिः अस्य प्रथम अध्यायस्य एते विषयाः ज्ञाताः। धन्यवादः।